ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று பகவான் கிருஷ்ணரின் பிறந்தநாள் ஸ்ரீ ஜெயந்தி ஜெயந்தி பாஞ்சராத்திர ஜெயந்தி மற்றும் இன்று துர்கா ஜெயந்தி துர்கா நவமி மற்றும் மங்களா கௌரி விரதம் நாம் இன்று பகவான் ஸ்ரீ கிருஷ்ணருடன் துர்கையையும் வணங்க நமக்கு காரிய தடைகள் நீங்கி செயலில் வெற்றியும் ஜெயமும் உண்டாகும் இன்று ஸ்ரீ ஜெயந்தி சொல்ல நன்மைகள் பல தந்திடும் சுவாமி தேசிகனின் ஸ்ரீ கோபால விம்சதி பாராயணம் செய்யலாம் விம்சதி என்றால் இருபது இந்த இருபது ஸ்லோகங்களை சுவாமி தேசிகன் திருவஹிந்திபுரம் திவ்ய தேசத்தில் உள்ள ஸ்ரீ ராஜகோபாலின் அர்ச்சாமூர்த்தியின் அழகில் மயங்கி ஏற்றினார் இதை ஸ்ரீ ஜெயந்தியில் பாராயணம் செய்ய விசேஷ பலன் தரும் இது வாழ்வில் ஒருவருக்கு வரும் துன்பங்களை தடைகளை கடக்க வழிவகுக்கிறது காரிய ஜெயத்தை தருகிறது மற்றும் செவ்வாய்க்கிழமையுடன் இணைந்துள்ள துர்கா ஜெயந்தி என்று சொல்லப்படும் இந்த தினத்தில் தேவி மகாத்மியத்தின் சாரமும் அதில் உள்ள எழுநூறு ஸ்லோகங்கள் பாராயணம் செய்த தரும் ஸ்ரீ துர்கா சப்த ஸ்லோகியும் பாராயணம் செய்யலாம் இதனால் சகல மனோஷங்கடங்களும் நீங்கி நல்ல நிலையை அடையலாம் இதை சொல்வோருக்கு விரும்பத்தக்கன கிடைக்கும் விளக்க வேண்டுவற்றை தள்ளுவாள் அன்னை துர்காதேவி தர்ம அர்த்த காம மோட்சம் என்ற நால்வகை பேர்

वन्दे वृन्दावनचरं वल्लवीजनवल्लभं जयन्तीसंभवन्दाम वैजयन्ती विभूषणं वाचं निजाकरसिकां प्रसमीक्षमाणः वक्त्रविन्दविनिवेशित पाञ्चजन्यः वर्णः त्रिकोणरुचिरे वरपुण्डरीके बद्धासनो जयति वल्लभचक्रवर्ती आम्नाय गन्धिरुदितस्फुरितादरोष्टम् आश्राविलेक्षणमनुक्षण गोपालडिम्बवपुषं कुकणा न्दयमवैमि परं पुमांसम् आविर्भवत्वनिभृताभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादं दध्नानि मन्दमुकरेण निबद्धतालं नाथस्य नन्दभवने नवनीतनाट्यम् र्तुं कुम्भे विनिहितकर स्वादु हैयङ्गवीनं दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषां पायादीशत् नापगच्छन् नापगच्छन्न तिष्ठन् मिथ्या गोपस्सपदि नयने मेलयन् विश्वगोप्ता व्रजयोषिदपाङ्गवेदनीयम् मथुराभाग्यमनन्यभोग्यमीडे वसुदेववधूस्तनन्दयं तत् किमपि ब्रह्म किशोरभावदृश्यं परिवर्तितकन्दरं वयेण स्मितपुल्लादरपल्लवं स्मरामि विटपित्वनिरासकं कयोचित् विपुलोलूकलकर्षकं कुमारं निकटेषु निशामयामि नित्यम् निगमान्तैरदुनापि मृग्यमाणं यमलार्जुनदृष्टबालकेलिं यमुना साक्षिकयौवनं युवानं पदवीं मदवीयसिं विमुक्तेः अटवीं सम्पदमम्बुवाहयन्तीं अरुणा करुणां कारणमानुषीं भजामि अनिमेष निषेवनीयमक्ष्णोः अजगदौवनमाविरस्तु चित्ते कलकायितकुन्तलं कलापैः करुणोन्मादकविग्रहं महोमि अनुयायिमनुज्ञवंशनालैः अवतु स्पर्शितवल्लवीविमोहैः अनघस्मितशीतलैरसौ माम् अनुकम्पासरिदम्बुजैरपाङ्गैः अदराकितचारुवंशनालाः मकुटालम्बिमयूरपिचमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभासन्तु ममान्तिमप्रयाणे अखिलान्वलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनाम् अभिलाक्रमदूरमाभिरूप्यं हृदिमुग्धसिखण्डमण्डनः लिखितः केन ममैषशिल्पिना मदनाधुरवल्लवाङ्गणा वदनाम्बोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्पिषे कलयामि विमुग्धवल्लवी वलयाभाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलय शिञ्जा शीतलैर्हस्ततालैः रक्षा गोपवेशस्य विष्णोः अदरमणिसुधायामंशवान् वंशनालः चित्राकल्पश्रवसि कलयल्लाङ्गली कर्णपूरम् बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं ददानक दा गुञ्जाबद्धामुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कितव कोपि कौमारहारी करकिसलये दक्षिणेन्यस्तधन्याम् अंसे सन्नि पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखलादत्तमेणुः गुञ्जापीडस्फुरितचिकुरो गोपकन्या प्रत्यालीडस्थितिमधिगतां प्राप्तगाडाङ्कपालिं पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः वस्त्रायन्त्रप्रणिहितकरो वारिक्रीडानि बिडवसनो वल्लवीवल्लभोणः वासो कृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मे रोजयति ललिता मास्तितः कुन्दशाकां सव्रीडाभिस्तदनुवसने कामी कश्चित् करकमलयो रञ्जलिं याच वासो कृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मे रोजयति ललिता मास्तितः कुन्दशाकां सव्रीडाभिस्तदनुवसने ताभिरभ्यतमाने कामी कश्चित् करकमलयो रञ्जलिं याच इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवत इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियं कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीवेदान्तदेशिककृतं श्री, श्री गोपालविंशतिस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः हरिः ॐ श्री दुर्गा सप्तश्लोकी अथ सप्तश्लोकी दुर्गा शिव उवाच देवित्वं भक्तसुलभे सर्वकार्यविदायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देवी उवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते ॐ अस्य श्रीदुर्गासप्तश्लोकीस्तोत्रमहामन्त्रस्य नारायणऋषिः अनुष्टुबादीनि चन्दांसि श्रीमहाकालीमहालक्ष्मीमहासरस्व स्वत्यो देवताः श्रीदुर्गाप्रीत्यर्थं दुर्गाप्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवती हिसा। सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणीकात्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये शरण्येत्रयम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे समन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते रोगा न हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति सर्वा बाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् इति श्रीदुर्गासप्तश्लोकी सम्पूर्णा श्रीगुरुभ्यो नमः